जय श्री कृष्ण। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं। जैदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धन समृद्ध स्यात् शूद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात्। कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम्। भक्तिमानः सदोत्थाय शुचि सद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलै ज्ञाति प्राधान्यमेव च। अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं। न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित्। जन्म मृत्यु जरा व्याधि भयन्नैवोपजायते। इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः। युज्येतात्मसुखः शान्तिः श्रीतृति स्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यन् न लोभो नाशुभा मतिः। भवन्ति कृत्पुण्यानां भक्तानां पुरुषोत्तमे। द्योतचन्द्रार्कनक्षत्रा खन्दिशो भूर्महो दधिः। वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं। जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं द्युतिः। वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानामाचारः प्रथमं परिकल्पते। आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः। जंगमा जंगमै चेदै जगन्नारायणोद्भवम्। योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च। वेदाशास्त्राणि विज्ञानम् एतत् सर्वै जनार्दनात्। एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः। त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमं स्तवम भगवतो विष्णोर्व्यासेन कीर्तितं। पठेद्य इच्छेत् पुरुषः श्रेय प्राप्तुं सुखानि च। विश्वेश्वरमजं देवै जगतः प्रभवाप्ययम्। भवन्ति ये पुष्कराक्षन् न ते यान्ति पराभवम्। ॐ तत्सदिति श्रीमहाभारते शतसहस्र्यां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्य सहस्रनाम स्तोत्रम्। हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्। योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं। श्रीकृष्णं वन्दे जगद्गुरुम्। ओम श्री कृष्णार्पणमस्तु।